Hassan. He is living there. He is having one Pathshala, one Gurukula under the guidance of Uttarajamatha Swamiji. Correct? Uttarajamatha Swamiji, Sri Satyatma Tirtha Swamigalu. He is teaching many students there. His students are. He is passed in here, Tarka, yes. And also Mimamsa. He has passed recently Mimamsa. Previously he was successful in Tarka Shastra. Now he make many successful students. One of them is G.K. Pranav Sharma. G.K. Pranav Sharma. प्रणव महोदय आगच्छतु प्रशंसापत्रं प्रमोदस्थानमिदं अस्माकं हिन्दी अकादमी हैदराबाद परिषदः यत् परिषदा अनया आर्थिकसाहाय्यं सम्प्राप्य आयुष्मान् जी.के. प्रणव शर्मा बंगलूरु पत्तनाभिजनः ब्रह्मश्रीयुतानां न्यायशाखा पंडितवरेण्यानां ब्रह्मश्री विजय विठलाचार्य संदल शास्त्री महाभागानां निकटे यथा संप्रदायं न्यायशास्त्रम् अधीत्य श्री कांची वेद वेदांत शास्त्र सभा श्री कांची कामकोटि पीठं कांचीपुरम संस्थया तेनालीपत्तने प्रचालितासु परीक्षासु प्रथमश्रेण्यां उत्तीर्णतां प्राप्त इति अकादमी चेयम् आत्मानं धन्यां संभावयति संदर्भेऽस्मिन् सहर्षमिदं प्रमाणीक्रियते परिषदानया यत् आयुष्मानयं प्रणव शर्मा तर्कविद्वन्मणिः इति उपाधिना पुरस्क्रियते इति आशास्ते चेयम् अकादमी यत् यो पंडितोऽयं प्रणव शर्मा आगामि काले स्वसदृशान् विदुषः सज्जीकरोतु इति अध्यक्षः पातूरी नागराजः। स्थानमिदम् अस्माकं हिन्दी अकादमी हैदराबाद परिषदः यत् परिषदा अनया परिषदा अनया आर्थिकसाहाय्यं सम्प्राप्य आयुष्मान् श्रीरंग कुलकर्णी शर्मा बेंगलूरु पत्तनाभिजनः ब्रह्मश्रीयुतानां न्यायशाखा पंडितवरेण्यानां ब्रह्मश्री विजय विठलाचार्य संदल शास्त्री महाभागानां निकटे यथा संप्रदायं न्यायशास्त्रम् अधीत्य श्री कांची वेद वेदांत शास्त्र सभा श्री कांची कामकोटि पीठं कांचीपुरम संस्थया तेनालीपत्तने प्रचालितासु परीक्षासु तृतीय श्रेण्याम् उत्तीर्णतां प्राप्त इति अकादमी चेयम् आत्मानं धन्यां संभावयति संदर्भेऽस्मिन् सहर्षमिदं प्रमाणीक्रियते परिषदा अनया यत् आयुष्मानयं श्रीरंग कुलकर्णी शर्मा तर्कविद्वन्मणिः इत्युपाधिना पुरस्क्रियते इति आशास्ते चेयम् अकादमी यत् यो पंडितोऽयं श्रीरंग कुलकर्णी शर्मा आगामि काले स्वसदृशान् विदुषः सज्जीकरोतु इति अध्यक्षः पातूरी नागराजः।
Hey